अथ षट्पञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच। सत्राजितः स्वतनयां कृष्णाय कृतकिल्बिषः स्यमन्तकेन मणिना स्वयमुद्यम्य दत्तवान्। राजोवाच। सत्राजितः किमकरोद् ब्रह्मन् कृष्णस्य किल्बिषं स्यमन्तकः कुतस्तस्य कस्माद् दत्ता सुता हरेः। श्रीशुक उवाच। आसीत् सत्राजितः सूर्यो भक्तस्य परमः सखा प्रीतस्तस्मै मणिं प्रादात् सूर्यस्तुष्टः स्यमन्तकं सतं बिभ्रन् मणिं कण्ठे भ्राजमानो यथा रविः प्रविष्टो द्वारकां राजंस्तेजसा नोपलक्षितः तं विलोक्य जना दूरात् तेजसा मुष्टदृष्टयः दिव्यतेक्षैर्भगवते शशंसुः सूर्यशङ्किताः। नारायण नमस्तेस्तु शङ्खचक्रगदाधर दामोदरारविन्दाक्ष गोविन्द यदुनन्दन। एष आयाति सविता त्वां दिदृक्षुर्जगत्पते मुष्णन् गभस्ति चक्रेण नृणां चक्षुंषि तिग्मगुः नन्वन्विच्छन्ति ते मार्गं त्रिलोक्यां विबुधर्षभाः ज्ञात्वाद्य गूढं यदुषु द्रष्टुं त्वां यात्यजः प्रभो। श्रीशुक उवाच। निशम्य बालवचनं प्रहस्याम्बुजलोचनः प्राहनासौरविर्देवः सत्राजिन्मणिना ज्वलन् सत्राजित् स्वगृहं श्रीमत्कृतकौतुकमङ्गलं प्रविश्य देवसदने मणिं विप्रैर्न्यवेशयत् दिने दिने स्वर्णभारा नष्टौ ससृजति प्रभो दुर्भिक्षमार्यरिष्टानि सर्पाधिव्याधयो शुभाः न सन्ति मायिनस्तत्र यत्रास्तेभ्यर्चितो मणिः स याचितो मणिं क्वापि यदुराजाय शौरिणा नैवार्थकामुकः प्रादाद्याज्ञा भङ्गमतर्कयन् तमेकदा मणिं कण्ठे प्रतिमुच्य महाप्रभं प्रसेनो हयमारुह्य मृगयां व्यचरद्वने प्रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी गिरिं विषञ्जाम्बवता निहतो मणिमिच्छता सोऽपि चक्रे कुमारस्य मणिं क्रीडनकं बिले अपश्यन् भ्रातरं भ्राता सत्राजित्पर्यतप्यत प्रायः कृष्णेन निहतो मणिग्रीवो वनं गतः भ्राता ममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः भगवांस्तदुपश्रुत्य दुर्यशो लिप्तमात्मनि मार्ष्टुं प्रसेन पदवीमन्वपद्यत नागरैः हतं प्रसेनमश्वं च वीक्ष्य केसरिणा वने तं चाद्रिपृष्ठे निहतं वृक्षेण ददृशुर्जनाः वृक्षराजबिलं भीममन्धेन तमसावृतम् एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतं हर्तुं कृतमतिस्तस्मिन्नवतस्थेर्भकान्तिके तमपूर्वं नरं दृष्ट्वा धात्री चुक्रोश भीतवत् तच्छ्रुत्वाभ्यद्रवत्क्रुद्धो जाम्बवान् बलिनां वरः स वै भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् द्वन्द्वयुद्धं सुतुमुलम् उभयोर्विजिगीषतोः आयुधाश्मद्रुमैर्दोर्भिः क्रव्यार्थेष्येनयोरिव आसीत्तदष्टाविंशाहम् इतरेतरमुष्टिभिः वज्रनिष्पेषपरुषैरविश्रममहर्निशम् कृष्णमुष्टिविनिष्पात निष्पिष्टाङ्गोरुबन्धनः क्षीणसत्त्वः स्विन्नगात्रस्तमाहातीव विस्मितः जाने त्वां सर्वभूतानां प्राण ओजस्सहो बलं विष्णुं पुराणपुरुषं प्रभविष्णुमधीश्वरं त्वं हि विश्वसृजां स्रष्टा सृज्यानामपि यच्च सत् कालः कलयतामीशः पर आत्मा तथात्मनां यस्येष दुत्कलितरोषकटाक्षमोक्षैर्वर्त्मादिशत् क्षुभितनक्रतिमिङ्गिलोब्धिः सेतुः कृतः स्वयश उज्ज्वलिता च लङ्का रक्षः शिरांसि भुवि पेतुरिषुक्षतानि इति विज्ञातविज्ञानं वृक्षराजानमच्युतः व्याजहार महाराज भगवान् देवकीसुतः अभिमृश्यारविन्दाक्षः पाणिना शङ्करेण तं कृपया परया भक्तं प्रेम गम्भीरया गिरा मणिहेतोरिह प्राप्ता वयं वृक्षपते बिलं मिथ्याभिशापं प्रमृजन्नात्मनो मणिना मुना इत्युक्तः स्वां दुहितरं कन्यां जाम्बवतीं मुदा अर्हणार्थं स मणिना कृष्णायोपजहारः अदृष्ट्वा निर्गमं शौरेः प्रविष्टस्य बिलं जनाः प्रतीक्ष्य द्वादशाहानि दुःखिताः स्वपुरं ययुः
निशम्य देवकी देवी रुक्मिण्यानकदुन्दुभिः सुहृदो ज्ञातयो शोचन् बिलात् कृष्णमनिर्गतं सत्राजितं शपन्तस्ते दुःखिता द्वारकौकसः उपतस्थुर्महामायां दुर्गां कृष्णोपलब्धये तेषां तु देव्युपस्थानात् प्रत्यादिष्टाशिषास च प्रादुर्बभूव सिद्धार्थः सदारो हर्षयन् हरिः उपलभ्य ऋषिकेशं मृतं पुनरिवागतं सह पत्न्या मणिग्रीवं सर्वे जातमहोत्सवाः सत्राजितं समाहूय सभायां राजसन्निधौ प्राप्तिं चाख्याय भगवान् मणिं तस्मै न्यवेदयत् स चातिव्रीडितो रत्नं गृहीत्वा वाङ्मुखस्ततः अनुतप्यमानो भवनमगमत्स्वेन पाप्मनां सोऽनुध्यायंस्तदेवाघं बलवद्विग्रहाकुलः कथं मृजाम्यात्मरजः प्रसीदेद्वाच्युतः कथं किं कृत्वा साधु मह्यं स्यान्न शपेद्वा जनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपं दास्ये दुहितरं तस्मै स्त्रीरत्नं रत्नमेव च उपायोऽयं समीचीनस्तस्य शान्तिर्न चान्यथा एवं व्यवसितो बुद्ध्या सत्राजित्स्वसुतां शुभां मणिं च स्वयमुद्यम्य कृष्णायोपजहारः तां सत्यभामां भगवान् उपयेमे यथाविधि बहुभिर्याचितां शीलरूपौदार्यगुणान्वितां भगवानाह न मणिं प्रतीच्छामो वयं नृप तवास्तां देवभक्तस्य वयं च फलभागिनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे स्यमन्तकोपाख्याने षट्पञ्चाशत्तमोऽध्यायः।